अस्तु जी। ओम वक्रतुंड महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारंभं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुर्ब्रह्मा साक्षात् कृतं दयानन्दं परमार्थस्वरूपिणं तत्त्वज्ञानप्रशास्तारं प्रणतोऽस्मि परं पदम्। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। कृपया मया सह रटन्तु। अल्पाक्षरम् असन्दिग्धम् अल्पाक्षरम् असन्दिग्धम् विश्वतो मुखम् सारवद्विश्वतोमुखम् स्तोभम् अनवद्यं च अस्तोभम् अनवद्यं च सूत्रं सूत्रविदो विदुः सूत्रं सूत्रविदो विदुः अयुन् अयून् ऋलृक् ऋलक् एओङ् एओङ् ऐ औच् ऐऔट् हयवरट् हयवरट् लन् लन् ञामाङ्घण्टम् ञामाङ्गणम् गभै जपै गढधश् गढधश् जबगढधश् जभगडदश् खफ छठथ छटतौ छटतौ कपै कपै शशसर् शशसर् हल् हल् इति माहेश्वराणि सूत्राणि इति माहेश्वराणि सूत्राणि अकुभविसर्जनीयानां कण्ठः अकुभविसर्जनीयानां कण्ठः यशानां तालु इचुयशानां ताडु ऋतुरशानां मूर्धा ऋतुरसानां मूर्धा ऋतुलसानां दन्ताः लितुलतानां दन्ताः उपध्मानीयानाम् ओष्ठौ ऊपु उपद्मानीयानाम् ओष्ठौ ञामाङ्गणानां नासिका च एतैतोः कण्ठतालु हेदैतोः कण्ठतालु ओदौ तोः कण्ठ ओष्ठम् ओदौतोः कण्ठ ओष्ठम् वकारस्य दन्त ओष्ठम् वकारस्य दन्त ओष्ठम् जिह्वा मूलीयस्य जिह्वा मूल्यम्
जिह्वामूलीयस्य जिह्वामूल्यं नासिका अनुस्वारस्य नासिका नासिकानुस्वारस्य रामो राजमनिः सदा विजयते रामं रमेशं भजे। रामो राजमणिः सदा राजमणिः रामं रमेशं भजे। रामेणाभिहता निशाचरचमूः रामाय तस्मै नमः। रामेणाभिहता निशाचरचमूः रामाय तस्मै नमः। रामान्नास्ति परायणं परतरं रामस्य दासोऽस्म्यहम्। रामानापरायणं परतरं रामस्य दासोऽस्म्यहम्। रामे चित्तलयः सदा भवतु मे ओ राम मामुद्धर। रामे चित्तलयः सदा भवतु मे ओ राम मामुद्धर। संहितैकपदे नित्या संहितैकपदे नित्या नित्या धातूपसर्गयोः नित्या धातुपसर्गयोः नित्या समासे वाक्ये तु नित्या समासे वाक्ये तु सा विवक्षामपेक्षते। सा क्षामपेक्षते। गतवर्गे अस्माभिः दृष्टम् एतत् तदोः इति एतत् शब्दस्य तथा तत् शब्दस्य रूपे तयोः रूपे यदि विसर्गः अस्ति चेत् विसर्गस्य लोपः भवति। कदा लोपः भवति? व्यञ्जने परे। अत्र हलिपरे व्यञ्जने परे। अत्र पश्यतु तत् शब्दः अस्ति किल दकारान्तः पुल्लिङ्गः जानाति किल रूपं कण्ठस्थं कृतम्। अत्र पश्यतु अत्र तत् शब्दस्य रूपाणि अस्ति किल। आं जी। कस्मिन् रूपे विसर्गः अस्ति? प्रथमा विभक्ति एकवचनम्। एषः एतत् तदोः प्रथमा विभक्ति अस्ति किल तत्र सः केवलं पुल्लिङ्गे एव सः अस्ति। सूत्रमस्ति एतत् तदोः सुलोपः। सु इत्युक्ते किम्? सु सुप्रत्ययः। सुप्रत्यय कुत्र अस्ति? कस्य कस्यां कस्याः विभक्त्याः अनन्तरं वचनस्य प्रत्ययः सु? प्रथमा विभक्ति एकवचनं। प्रथमा विभक्ति एकवचन प्रत्यय। अत्र पश्यतु राम प्लस सु सु अस्ति किल। प्रथमा विभक्ति एकवचन प्रत्ययः सु। अत्र पश्यतु एकनिमिषम्। अत्र अस्ति सु औजस् अम् औक्षस् इति अस्ति। अत्र पश्यतु सु कुत्र अस्ति? सु प्रथमा विभक्ति एकवचन प्रत्ययः सु। तस्य लोपः भवति। कस्य शब्दस्य? तत् शब्दस्य। इदानीं पश्यतु तत् शब्दस्य रूपं तत् शब्दस्य रूपं प्रथमा विभक्ति एकवचन प्रत्ययः तु सु। तत्शब्दस्य प्रथमा विभक्ति रूपं सः। अत्र विसर्गात् पूर्वं सु एव अस्ति। प्रत्ययः सु एव आसीत्। तदेव अनन्तरं रु भूत्वा अनन्तरं विसर्गः अभवत् सः इति। तस्य सः विसर्गः किल। तस्य विसर्गस्य लोपः भवति। कदा लोपः भवति? व्यञ्जने परे। केवलं पुल्लिङ्गे एव तत्शब्दस्य प्रथमा विभक्ति एकवचनरूपे विसर्गः अस्ति। स्त्रीलिङ्गे अस्ति वा? स्त्रीलिङ्ग तु तकारान्त एव हलन्त एव।
तत्र आं जि। तत्र विसर्गः अस्ति वा एकवचनरूपे? नास्ति। नास्ति जि। नपुंसकलिङ्गे अस्ति वा? नास्ति जि। नपुंसकलिङ्गरूपं किं? प्रथमाविभक्ति एकवचनरूपं तत्। तत्। अतः नपुंसकलिङ्गे नास्ति, स्त्रीलिङ्गे नास्ति, केवलं पुल्लिङ्गे एव, केवलं पुल्लिङ्गे एव। तद्वदेव एषः अपि, एतत् शब्दस्य अपि केवलं पुल्लिङ्गे एव प्रथमा विभक्ति एकवचनरूपम् एषः। स्त्रीलिङ्गे तु एषा भवति, नपुंसकलिङ्गे एतत् भवति। एतत् भवति। अतः सः एषः इति प्रथमा विभक्ति एकवचन पुल्लिङ्ग प्रथमा विभक्ति एकवचन रूपम् अस्ति किल? आं जि। तस्य रूपस्य अन्ते विसर्गः अस्ति किल? तस्य लोपः भवति। कदा लोपः भवति? व्यञ्जने परे। तदेव अस्य सूत्रस्य अर्थः। पश्यतु, एतत् तदोः सुलोपः इति। एतत् तदोः कुत्र अस्ति? एतत् तदोः सुलोपः, एतत् तदोः सुलोपः हलि। एतत् तदोः सुलोपः हलि। अकोः अन्यसमासे कृपया तस्य आवश्यकं नास्ति इदानीं। केवलं सूत्रे एतत् तदोः सुलोपः भवति। कदा भवति? हलि, हलि परे। तदेव सूत्रः, तदेव सूत्रं, सूत्रस्य वृत्तिः एतावत् भवति। एतत् तद् शब्दयोः परस्य सुप्रत्ययस्य लोपः भवति हलि परे। कुत्र अस्ति? सपादसप्ताध्याय्यां वर्तते एतत् सूत्रं 6.1.132। यदि विसर्गात् सः एषः परे ख ख अस्ति चेदपि किं भवति? विसर्गस्य लोपः भवति। कदापि तस्य स्थाने जिह्वामूलीय अथवा उपध्मानीयस्य आदेश, उपध्मानीयानाम् आदेशाः न भवन्ति। किं भवति? क चेत् ककर्ष व्यञ्जनानि वा अथवा केवलं किमपि व्यञ्जनं भवति चेत् विसर्गस्य लोपः भवति। अस्तु जि। किमपि व्यञ्जनं यदि ख ख भवति चेत् पूर्वं किं पठितं? यदि ख ख भवति चेत् अथवा फ फ भवति चेत् विसर्गस्य किं भवति? लोपः भवति। न लोपः भवति। इदानीम् अत्र न, पूर्वं हाफ् मात्रा, अर्धमात्रा आदेशः भवति किल? तस्य नाम एव जिह्वामूलीयः उपध्मानीयः इति भवति। किन्तु अत्र अर्धविसर्ग आदेशः न भवति, लोपः एव भवति। कस्य लोपः? विसर्गस्य लोपः। कस्य विसर्गस्य? एतत् तदोः विसर्गस्य। अवगच्छन्ति? केवलम् एतत् तत् शब्दयोः एव, न अन्यशब्दस्य, अन्यशब्दानां विसर्गः। अन्यशब्दानां विसर्गस्य लोपः न भवति। तत्तु गरि परे किं भवति? गरि भवति विसर्गस्य स्थाने सकार आदेशः अपि भवितुं शक्यते, अथवा यदि ख ख फ फ भवति चेत् अर्धविसर्गादेशः अपि भवितुं शक्यते। केवलम् एतत् तत् शब्दयोः एव सुप्रत्ययः, विसर्गः, लोपः भवति व्यञ्जने परे इति ज्ञातव्यम्। इदानीम् एतद् दृष्टं, सूत्रं दृष्टम्। अत्र अन्य उदाहरणम्। अत्र यदि व्यञ्जने परे लोपः भवति, सम्यक्। यदि स्वरे परे किं भवति? स्वरे परे किं भवति? उकारादेशः भवति विसर्गस्य स्थाने, विसर्गात् पूर्वं। विसर्गः इत्युक्ते केवलं रु एव। रु पूर्वं किम् अस्ति? अकारः अस्ति। अत्र सकार प्लस् अ, अकारः अस्ति, अकारः अस्ति, परः अपि अकारः। अतः रोगो स्थाने उकारादेशः भवति। उकारादेशं कृत्वा अनन्तरं पुनः गुणादेशः भवति, सो, अनन्तरं पूर्वरूपसन्धिः भवति, सोऽहम् इति। अवगच्छन्तु? यदि अत्र पश्यतु, सः प्लस अगच्छत्, सः प्लस अगच्छत्। कृपया सन्धिं कृत्वा वदतु, रूपं।
किम् अभवत्? जी सो अगच्छ सो गच्छत् भवति। ततः पूर्वं तद्वदेव सो गच्छत् विसर्गस्य किं भवति? विसर्गस्य स्थाने उकारादेशः भूत्वा अनन्तरं गुणादेशः अनन्तरं पूर्वरूपसन्धि। पूर्वरूपसन्धि। इदानीं सः प्लस आगच्छति चेत् किं भवति? विसर्गस्य लोपः भवति। विसर्गस्य सम्यक् विसर्गस्य लोपः भवति। कथं लोपः भवति? जी परवर्णः आकारः अस्ति इति कारणेन। वदतु किं सूत्रम्? व्यञ्जने परे विसर्गस्य लोपः भवति। अत्र तु जी स्वरे एव। सम्यक् अशि वदतु। अशि परे किं भवति? विसर्गस्य लोपः भवति। न विसर्गस्य न लोपो भवति। अत्र विसर्गः तु पूर्वं सु अस्ति। सु इत्युक्ते तत्र सकार पदान्तसकारः एव किल? आं जी। अनन्तरं पदान्तसकारस्थाने रु आदेशः भवति। रु इत्युक्ते केवलं रेपः एव। अनन्तरं रोः पूर्वम् अकारः अस्ति, परः आकारः अस्ति। तत्कारणात् रोः स्थाने यकार आदेशः भवति। यकार आदेशः पूर्वं दृष्टं किल? बो भगो अगो अपूर्वस्य योषि अकार यकार आदेशः भवति। अनन्तरं सयागच्छति इति एकं रूपम्, अन्यरूपम् अपि अस्ति स आगच्छति। स आगच्छति इति। अत्र विसर्गस्य लोपः नास्ति। विसर्गस्य न लोपः भवति। यकारादेश विसर्गस्य स्थाने यकारादेशः भूत्वा यकारस्य लोपः भवति, न विसर्गस्य लोपः। अत्र विसर्गः न दृष्टः। विसर्गः न दृष्टः। किमर्थं? विसर्गस्य स्थाने यकारः आदेशः भूत्वा तस्य लोपः अभवत्। अवगच्छति कथं रूपमस्ति? आं जी। सूत्रं बो बगो अगो अपूर्वस्य। सूत्रसङ्ख्या जानाति वा? कुत्र अस्ति? त्रिपादौ वा सप्तसप्ताध्यायं वा? बो बगो अगो अपूर्वस्य त्रिपादौ अस्ति। 8317 अस्तु जी। 8317 त्रिपादौ एव अस्ति। यकारादेशः कुत्र अस्ति? त्रिपादौ एव अस्ति। आं जी। कृपया पुनः अष्टाध्यायीं पुस्तकमस्ति वा? यदि हार्ड कॉपी अस्ति चेत् PDF अस्ति जी। PDF अथवा हार्ड कॉपी अस्ति चेत् पुनः पठनीयम्। अस्तु निश्चयेन जी। पश्यतु 8317 अष्टम अध्याये तृतीयपादौ 17 सूत्रम्। बो बगो अगो अपूर्वस्य योषि। केवलम् अपूर्वस्य योषि एव आवश्यकम्। अपूर्वस्य इत्युक्ते अवर्णः पूर्वः भवति चेत्, अनन्तरम् अश्वर्णः चेत् किं भवति? रोगोस्थाने यकारः आदेशः भवति। यकारस्य लोपः भवति। कथं लोपः भवति? केन सूत्रेण? लोपः शाकल्यस्य इति 1819 सूत्रमस्ति किल? लोपः भवति, विकल्पेन लोपः भवति। यदि व्यञ्जनम् अस्ति चेत् लोपः अवश्यं भवति। खलि सर्वेषाम् इति 8322 अस्ति किल? 8322 व्यञ्जने परे यकारस्य अवश्यं लोपः भवति। स्वरे परे लोपः विकल्पेन भवति। व्यञ्जने परे लोपः भवति एव। आं जी, अवश्यं भवति। अस्तु। 8322 हलि सर्वेषां। सर्वेषाम् इत्युक्ते किम्? ऑलवेज। आं जी। ऑलवेज एट ऑल प्लेस। सर्व अलि परे कस्मात् परे? विसर्गात् यकारात्। अत्र व्योः इत्यपि अनुवृत्तिः भवति। व्योः इत्युक्ते वकारस्य यकारस्य लोपः हलि परे
सर्वेषाम् अवश्यं भवति इत्यर्थः। हलि सर्वेषाम् इति सूत्रमस्ति किल 8322 तस्य अर्थः भवति हलिपरे सर्वेषाम् आल्वेस् यकारस्य लोपः भवति। व्योः इति अस्ति किल वकार यकारयोः व्योः वकार तथा यकारयोः लोपः भवति सर्वेषां भवति हलिपरे न केवल शाक्ल्यस्य मतेन सर्वेषां भवति। यदि आचार्य कोऽपि आचार्यस्य नाम अस्ति चेत् विकल्पः अस्ति अत्र हलि सर्वेषाम् इति अत्र तु कोऽपि आचार्यस्य नाम नास्ति। पाणिनिमहर्षि वदति अत्र हलिपरे सर्वेषां मते सर्वेषाम् इत्युक्ते अकॉर्डिंग टू ऑल एवरीबडीज व्यू सर्वेषां not सर्वत्र सर्वेषां मीन्स अकॉर्डिंग टू एवरीवन अकॉर्डिंग टू ऑल सर्वेषां मते हलिपरे पकारः तथा यकारः तस्य लोपः अवश्यं भवति हलि सर्वेषाम्। अस्तु जी। Understand? आम जी। So hali sarvesham 8322. We have seen, I think 8322 purvam, right? I told this. Yes ji. Atra asti sarvesham mate dirgha akarat parasya ru ashi pare atra pashya drishtameva ashi pare adesha yakarasya तथा वकारस्यापि लोपः अवश्यं भवति अत्र सर्वेषां मते अकॉर्डिंग टू एवरीवन सर्वेषां मते लोपः अवश्यं भवति। अनन्तरम् इदानीं कृपया पठतु अत्र 24 अहं किं लिखामि अत्र पठतु। Visarga will be replaced by repa when preceded by any vowel other than a or a and followed by ach or hush. What does it mean? जी विसर्गस्य स्थाने रेपः भवति यदि परवर्णः स्वर अक्षराणि अकार आकारः विना अन्य स्वरः आगच्छति चेत्। कृपया एतद् ज्ञातव्यम् अत्र कोऽपि सूत्रं नास्ति। That is why inferred अनुमानं not अनुमानं okay this is not अनुमान it is inferred it is understood। विसर्गा यदि विसर्गात् पूर्वम् अकारः अथवा आकारः अस्ति चेतेव विसर्गस्य परिवर्तनं भवति। यदि अन्य स्वरः अस्ति चेत् किमपि न परिवर्तनं भवति। राइट अंडरस्टैंड शांभवी जी स्वाति अर्पिता। आम जी। यदि विसर्गात् पूर्वम् अकारः अथवा आकारः अस्ति चेतेव विसर्गस्य किञ्चित् परिवर्तनं भवति। यदि अन्यवर्णः अन्य स्वरः अस्ति चेत् किं भवति किमपि न भवति। अत्र पश्यतु उदाहरणं हरिः प्लस गच्छति हरिः प्लस गच्छति अत्र विसर्ग अस्ति किल तस्मिन् स्थाने किं पूर्वम् आसीत् रेपः सम्यक् हरिर् प्लस गच्छति रेपस्य स्थाने पूर्वं किम् आसीत् रुङ् सम्यक् रुङ् अतः रू एव अस्ति रू एव रोः पूर्वं पदान्तसकारः सकारः एव सम्यक् सकारः एव सकार सु एव प्रत्ययः सकारः एव सकारस्य स्थाने रू भवति रू इत्युक्ते केवलं रेपः एव रू इत्युक्ते केवलं रेपः एव हरिर् प्लस गच्छति किं भवति हरिर् प्लस गच्छति किमपि न भवति मेलनं भवति केवलं मेलनमेव एतत्तु न एषः न सन्धिः एव हरिर् गच्छति इति भवति मेलनम् एव किमर्थं किमपि न भवति अत्र सु
अथवा विसर्गात् पूर्वं किम् अस्ति इकारः अस्ति यदि इकारः उकारः ऋकारः कोऽपि वर्णः अस्ति चेत् अवर्णं वर्जयित्वा किमपि वर्णः अस्ति चेत् स्वरः अस्ति चेत् केवलं किं करणीयं रेपः तत्र अस्ति इति ज्ञातव्यम् अनन्तरं किं भवति केवलं मेलनम् एव भवति हरिः प्लस् गच्छति हरिर्गच्छति इति अन्य उदाहरणं वदामि पश्यतु हरिः प्लस् गच्छति हरिर्गच्छति अत्र किमपि सूत्रं नास्ति एतत्तु इन्फर्ड we have to infer इदानीं पश्यतु हरिः आगच्छति किं भवति इदानीं हरिः प्लस् आगच्छति हरि आगच्छति हरिरागच्छति अत्रापि किं भवति रेफः अस्ति आकारः केवलं मेलनमेव किल आं जी केवलं मेलनमेव हरिरागच्छति किमर्थं मेलनं विसर्गात् पूर्वम् अवर्णः नास्ति अतः केवलं मेलनम् एव हरिरागच्छति इति ज्ञातव्यं किमपि सूत्रं नास्ति एतत्तु इन्फरेन्स् इदानीम् अनन्तरं एतत् पश्यतु अत्र कृपया पठतु एतत् Visargah room when preceded by other than akaraha and followed by repha will become lopaha and the preceding an becomes dirgaha. Yes. What do you understand? Rori. Tadeva Sutram. Rori. Visarga ityukte ru. विसर्गः अथवा विसर्गः तु रोगो भवति अथवा अव्ययस्य रेपादेव भवति विसर्गः किल आं जी रोगो रु इति एतस्य अपि रेपः अस्ति अव्ययस्य अपि रेपः अस्ति यथा प्रातर् इति तस्य रेपस्य किं भवति यदि रेपात् पूर्वं अन्यवर्णः अस्ति चेत् अकारं वर्जयित्वा अन्यवर्णः अस्ति चेत् अनन्तरं रेपः अस्ति चेत् किं भवति लोपः भवति कस्य लोपः भवति विसर्गस्य लोपः भवति विसर्गस्य लोपः भवति अनन्तरं विसर्गात् पूर्वं यत् अट् अस्ति तस्य दीर्घः भवति तस्य दीर्घः भवति इति अत्र उदाहरणं पश्यतु एतत्तु ये अनन्तरं प्रथमं ये पश्यामः अत्र विसर्गः इत्युक्ते रु संस्कृते लिखामि रोः पूर्वं किमस्ति अकारं वर्जयित्वा आं जी अकारं वर्जयित्वा कोऽपि स्वरवर्णः अस्ति चेत् अनन्तरं परे रेपः भवति रोः पूर्वम् अकारं वर्जयित्वा कोऽपि स्वरवर्णः अस्ति चेत् रोः परे रेपः अस्ति यदि विसर्गस्य लोपः भवति एकनिमिषं रोः पूर्वं I will write it technically. कृपया पश्यतु रोः पूर्वम् अकारं वर्जयित्वा कोऽपि वर्णः अस्ति चेत्
रोः परे रेपः अस्ति चेत् ओके रेपः अस्ति चेत् लिखामि अनन्तरं लिखामि अस्ति चेत् अनन्तरं रोः पूर्वम् अकारं वर्जयित्वा कोऽपि स्वरवर्णः अस्ति चेत् रोः परे रेपः अस्ति चेत् किं भवति रोः रोः इत्युक्ते विसर्गः एव तस्य रोः विसर्गः तस्य लोपः भवति रोः पूर्वं यः स्वरवर्णः अस्ति किल आं जी यः वर्णः अस्ति तस्य दीर्घः भवति दीर्घः भवति कोऽपि स्वरवर्णः न केवलम् अण् रोः पूर्वं यः अण् वर्णः अस्ति अण् इत्युक्ते केवलम् अ इ उ अ इ उ तस्य दीर्घः भवति अत्र उदाहरणं पश्यतु एग्जाम्पल् ए उदाहरणं अग्निस् अग्निः अग्नयः अग्निस् प्रथमा विभक्ति एकवचनम् अग्निस् प्लस् रोचते अत्र सकारः अस्ति कुत्र अस्ति पदान्ते अस्ति पदान्ते वर्तमानस्य सकारस्य स्थाने रु आदेशः भवति रु इत्युक्ते उकारः तु अनुबन्धः किल तस्य तत्तु इत् वर्णः तस्य लोपः भवति केवलं रेप एव अवशिष्यते नौ इदानीं पश्यतु रेपात् पूर्वं किम् अस्ति अकारं वर्जयित्वा कोऽपि अत्र किमस्ति अस्मिन् उदाहरणे रेपात् पूर्वं वाट् इस् दट् बिफोर् रेपा नकारः नकार क्षम्यताम् इकारः जी इकारः गकारः प्लस् नकार प्लस् इकारः इकारः तु अण्वर्णः किल आं जी आ इ इकारः अस्ति अनन्तरं किम् अस्ति रेपात् परं रेपः अस्ति रेपा प्लस् ओकार तत्कारणात् अत्र रेपस्य किं भवति लोपः भवति रेपा इत्युक्ते रोः तस्य लोपः भवति अनन्तरं पूर्व अण्वर्णस्य दीर्घः भवति अग्नि रोचते अग्निः इदानीं पश्यतु अग्निः रोचते बिकम् अग्निस् रोचते This Agnis Rojate, all these things only for our understanding. Okay. To make you understand, every time I'm writing Agnis. Here Sakara is, but Sakara already it is there. That has become only Agnihi. The word is individual padam is taken and you are joining with another word. How this Agnihi that came? It's because of the pratyaya, supratyaya. For your understanding only up to this line. You need not write every time. This is for your understanding. Agnihi means Agnir. Repa se sthane visarga adeshvati. Repa is because of ru is because of sakara. That you have to keep for your understanding only. I'm writing. Now, what will happen to the it's visarga? Visargat purum repa eva asti. Tasya lopah bhavati. Anantaram purva anvarnasya dirghah bhavati. Agni rochate iti. Katham bhavati etat roho ri iti sutrena. Adani pashyatu roho not rohori rahari rohri sandhi vichedam कृत्वा किं भवति अत्र rahari रि पदस्य का विभक्तिः रः पदस्य का विभक्तिः रः प्रथमा विभक्ति एकवचनं रः प्रथमा विभक्ति एकवचनं आदेशः कृपया पश्यतु इदानीम् अर्थः जानाति किल आं जि क्षम्यतां
अर्थः जानाति किल रोः पूर्वम् अकारं वर्जयित्वा कोऽपि वर्णः अस्ति चेत् रोः परे रेपः अस्ति चेत् रोः लोपः भवति रोः स्थाने लोपादेशः भवति अतः रः का विभक्तिः रः इत्युक्ते रेपः आम् जी इत्युक्ते रेपः रोः अतः एव अत्र मया लिखितं विसर्गः इति जी रः स्थानी वा जी रः स्थानी रः तु स्थानी एव स्थानी एव आम् जी षष्ठी विभक्ति षष्ठी विभक्ति एकवचनं तस्य स्थाने किम् आदेशः भवति कस्य आदेशः आदेशः दीर्घः न न न दीर्घादेशः लोपः आदेशः भवति लोपः सम्यक् वेरि गुड् लोपादेशः भवति निमित्तं तु री परे री इति पदस्य का विभक्तिः री सप्तमी विभक्तिः अस्तु जी अत्र पश्यतु रेपः परे रेपः अस्ति चेत् परे रेपः अस्ति चेत् रोः इत्युक्ते विसर्गस्य लोपः भवति अनन्तरं किं भवति पूर्व अनः दीर्घः भवति इति अवगच्छन्ति आम् जी अग्निः रोचते अत्र संस्कृतभारती पुस्तके अपि अस्ति ओके अनन्तरं पश्यतु रेप आफ् अव्ययं कृपया पठतु रेपः of avyayam when preceded by any letter and followed by repha will become lopah and preceding an becomes dirghah. Yes, actually A, B, it's only for your understanding I have written. Astu ji. Sutram is only Rory. Please understand, don't confuse with my writing. I wrote, I split into two parts for your understanding. अस्तु जी सूत्रं तु एकमेव रोरि रोरि इति युक्ते रः स्थाने किम् आदेशः कस्य आदेशः भवति लोपः तु अनुवृत्तिरूपेण अत्र आगच्छति अहं दर्शयामि लोपः आदेशः भवति रोः इति रः इत्युक्ते रेपस्य स्थाने किमपि रेपः यदि रोः रेपः अथवा अव्ययस्य रेपः किमपि रेपस्य स्थाने लोपः आदेशः भवति कदा भवति यदि रेपः परः अस्ति चेत् यथा अस्मिन् उदाहरणे अग्निः रोचते इति अनन्तरं किम् अस्ति रेपः अस्ति किल अस्ति चेत् किं भवति रेपस्य लोपः भवति तत्तु प्रथमकार्यम् अनन्तरं किं भवति दीर्घः भवति पूर्व अण् वर्णस्य दीर्घादेशः भवति तदेव अस्य सूत्रस्य सम्पूर्ण अर्थः इदानीं पश्यतु सूत्रपाठं पश्यतु रोरि कुत्र अस्ति रोरि सूत्रसङ्ख्या का 14 जी 8314 रः रोरि रो इत्युक्ते रः इत्युक्ते षष्ठी विभक्ति एकवचनं तदेव स्थानी चेत् षष्ठी विभक्ति चेत् किं प्रातिपदिकं रः इति पदस्य रेपः यथा मरुच्छब्दः भवति किल मरुतः तद्वदेव रहरि सन्धिविच्छेदं कृत्वा रहरि एव रः तु षष्ठी विभक्ति अतः प्रातिपदिकं केवलं रेपः एव रि इति अपि रेपः एव यथा मरुति भवति तद्वदेव रेपः एव प्रातिपदिकं रः इत्युक्ते रेपः तत्तु षष्ठी विभक्ति लोपः कुत्र अस्ति पूर्वसूत्रे अस्ति वा आम् जी लोपः तस्मात् सूत्रे अत्र अनुवृत्तिरूपेण आगच्छति रः लोपः भवति कदा रि परे तदेव सूत्रस्य अर्थः रः लोपः रेपस्य लोपः भवति रेपे परे तदेव अर्थः किन्तु अस्माकम् अवगमनार्थं सम्यक् अवगमनार्थम् अत्र मया एतावत् लिखितम् सरलार्थम् अहं लिखामि पश्यतु रेपस्य स्थाने लोपः भवति
लोपादेशः भवति तदा रेफे परे एतदेव सूत्रस्य सरलार्थः। अस्तु जी। अस्माकम् अवगमनार्थम् अत्र मया अत्र द्विविधा लिखितं पश्यतु। प्रथम उदाहरणं दृष्टम्, अनन्तरम् अत्र पश्यतु द्वितीय बि रेपा आफ् अव्ययम्। किमर्थम् अत्र रेपा आफ् अव्ययम् इति मया लिखितम्? उदाहरणं पश्यतु, पुनर् प्लस् रोचते, पुनर् प्लस् रोचते। अत्र रेपः अस्ति, रेपः तु अव्ययस्य रेपः। रेपात् परं किम् अस्ति? रेपः एव। रेपः अस्ति, अतः रेपस्य किं भवति? रेपात् रेपः अस्ति, रेपस्य स्थाने कस्य आदेशः भवति? लोपः आदेशः भवति। लोपः आदेशः भवति। रेपात् पूर्वं किम् अस्ति? अकारः। तस्य किं भवति? अकारः तु अन्वर्णः किल? आम् जी, आकारः भवति। आकारः भवति। पुनः रोचते इति रूपं। तद्वदेव बहिर् प्लस् रोचते। अत्र रेप् अव्ययस्य रेपः अस्ति, तस्मात् परे रोचते इति रेपः अस्ति। रः रि अस्ति, रः रि अस्ति, रेपात् रेपः अस्ति, अतः रेपस्य लोपः भूत्वा अनन्तरं पूर्वस्थितस्य अन्वर्णस्य दीर्घादेशः भवति। अतः भय प्लस रोचते, भगी रोचते इति रूपम् अवगच्छति? आम् जी। यथा पूर्व उदाहरणे अस्माभिः दृष्टं तद्वदेव। किमर्थं द्विधा दत्तं? कृपया पश्यतु, अत्र कौण्टर् एक्साम्पल्। पुल्लिङ्गः पुल्लिङ्गस् प्लस् रामः, पुल्लिङ्गः प्लस् रामः। अत्र पश्यतु, पुल्लिङ्गः अत्र किमस्ति? सकारः अस्ति। सकार पदान्त सकार तु रु एव, अतः किं भवति? पुल्लिङ्गरु प्लस् राम। अत्र रु अपि किमस्ति? रु अपि रेपः एव। रेपात् रेपः अस्ति, किं भवति? रेपात् रेपः, रेपस्य लोपः भूत्वा अनन्तरं पूर्व अन्वर्णस्य दीर्घादेशः भवति वा? नास्ति जी। यदि भवति चेत् किं भवति? पुल्लिङ्गा रामः भवति। तत्तु अशुद्धं, तत्तु अशुद्धं। तत्कारणात् एव अत्र मया लिखितं रेपा of Avya when preceded by any letter. Any letter means what? Including akara. Including akara. Akara. See the first one. Okay, the English one I have removed. Akaram varjagitva. Tasmat roho purvam. Akaram, except akara. If akara is there, what will happen? That is my counter example I have given. If akaram is there before ru, then rogosthane ukaraha adesha bhavati. Adesha bhutva anantaram gunadesha bhavati. Pullingo ramaha iti bhavati. Now you understand? Understand the difference between the two. Amji. This confusion will come. That is why I, for the sake of students, I split this into two. If my splitting is really confusing you, then you have to tell me. Okay. Okay, let me show that in English first, then we'll come and read this. You will understand it better. Please see this one. As I told, that simple vritti is repasya sthane lopadesha bhavati repe pare. That is all the sutra is. But for the sake of our understanding, I divided like this. Please see. Repa can be because of number one, ru. Repa can be because of the Avyaya Repa. That is number two, right? Okay, right? Understand? Amji. Now this Repa of Avyaya, when preceded by any letter and followed by Repa, then this Rori Sutram will apply and Repasya Lopaha Bhavati and the preceding one will become Dirgha. That you can apply. No problem in this. Whereas, if the Repa is born of Ru, then what will happen? If it is preceded by any letter, if I say it's a problem. If it is preceded by Akara, then what will happen? Preceded by Akara, followed by Repa. Repa is a hushed letter. It's a soft consonant, right? Amji.
preceded by a and followed by repa, that is a soft consonant, then what will happen? We have seen the sutram before. What is that sutra? उकारः आदेशः भवति. By ashicha, we have seen this, remember? आम् जी. Visarga preceded by a and followed by hash. Ukara will be the adesha and then guna will happen. Ato gataha, this we have seen before. We have to remember this. आम् जी. That is why I wrote like this for our understanding. Preceded by any letter other than akara. You will not see this vritti in Laghu Siddhanta Kaumudi or anywhere. This is my, because I thought the students may get confused. That is why I wrote like this. Okay. I split this into, Okay, ji. because there are two types of repa possible, and the any repa, whatever may be the repa, that will become lopa. That is what the sutram says. But if the repa is born of ru and the preceding letter is akara, which is unlettered, then the ru repa will not become lopa. It will get ukara adesha. Understand? आम् जी. That is why I given like this, pretty good too. Now I with comfortably can read it in Sanskritam. That is why I gave this counter example. What is counter example? Vyatireka udaharanam. Vyatireka udaharanam. Anvaya udaharanam, Vyatireka udaharanam. Anvaya udaharanam means udaharanam in keeping with the rule. That is Anvaya. Udaharanam contradicting the rule. Counter example. That is the counter example. Vyatireka udaharanam. Asya udaharanam tu Vyatireka udaharanam. Samskrite tasya nama eva Vyatireka. Vyatireka udaharanam. Atra pashyatu. Pullingaha. Pullingas. Pullinga shabdaha anantaram supratyaha pratama vibhakti ekavachana pratyaha pullingas. Padanta sakare kasya adesha bhavati ru adesha bhavati ru adesham krutva ru adikte ru eva roho purvam kim asti linga gaka ga akarah asti anantaram ashvarna asti ataha ashicha iti sutrena roho sthane ukara adesham krutva anantaram guna adesham krutva pullingo ramaha iti rupam. Yadyapi atra रेपात् रेपः अस्ति अपि किं भवति रेपस्य लोपः न भवति किमर्थं लोपः न भवति अत्र रेपः तु रोः रेपः तत्कारणात् लोपः न भवति एतत् सूत्रस्य प्रसक्तिः न भवति अशीच सूत्रस्य एव प्रसक्तिः भवति अंडरस्टैंड हेलो Yes, ji. yes both are quite so please रोरी सूत्रस्य प्रसक्तिः न भवति अशीच सूत्रस्य एव प्रसक्तिः भवति okay any doubt in this No, ji. अस्ति जी. really no doubt huh? Okay, I'm not sure. I mean, I'm happy about that, but if you said if you understand, I'm happy, but ideally doubt whether you don't have any doubts. Okay. Not like that, but it's a bit, but it is bit difficult to differentiate both. But we'll go through the material once again. Don't be complacent with the material. Okay. In spite of the material, you will not understand. I had a material all everything when I was when I want to learn Sanskritam. I could not understand anything. I need somebody to come and make me read. Then only I was able to read. I was able to understand. And after that, I developed on my own slowly. So, similarly for you also, don't be complacent with the material. Understand what is taught very clearly. Doubt is there, please ask. Now, idanim pashyatu. Atra repa of avyam asya anuvadam kurmaha. Kripya sahayam karotu. Katra katam anuvadam karaniyam. Repa of avyayam. अव्ययस्य रेपात् पूर्वं किमपि कोऽपि स्वरवर्णः अस्ति चेत् तस्य परे
तस्य परे रेपः अस्ति चेत् किं भवति? रेपस्य अतः विसर्गः विसर्गः रेपस्य इत्युक्ते रेपस्य लोपः भवति। लोपः भूत्वा तस्य पूर्वं यः अन्वर्णः अस्ति तस्य दीर्घः भवति। एतदेव अनुवादम् अत्र अवगच्छति? अव्ययस्य रेपात् पूर्वं कोऽपि स्वरवर्णः अस्ति चेत् तस्य परे रेपः अस्ति चेत् रेपस्य विसर्गस्य तु अस्माकम् अवगमनार्थं विसर्ग रेपस्य लोपः भवति। लोपः कृत्वा पूर्व अन्वर्णस्य दीर्घादेशः भवति। Understand these 2 points? Yes, Ji. But what is the simple meaning? Repasya lopa bhavati repe pare. Right? Yes. You don't? No, Ji. Can we see still some examples in this particular sentence? What example? This is what example. Udaharanam. 2 examples are given. Anvaya udaharanam, Vyatireka udaharanam. Which example? Please ask. Ji, that अन्वय उदाहरणमेव जी। इतोपि उदाहरणद्वयं पश्यामः। Okay. अत्र okay. संस्कृत भारती पुस्तके किञ्चित् वर्णं सन्ति, चिन्तयामि। एकनिमिषम्। रोरी अस्ति रोरी अत्र पश्यतु अस्माभिः उक्तं एतत् तदोः किल एतत् तदोः विसर्गः लोपः भवति इति आं जी एषः सः इत्यनयोः पदयोः विसर्गस्य अकारं विना यत्किञ्चित् वर्णे परे लोपः भवति इति यत्किञ्चित् वर्णे परे लोपः भवति उदाहरणम् अत्र पश्यतु अकारं वर्जयित्वा स्वरात् परस्य विसर्गस्य रेपे परे लोपः भवति एतदेव दृष्टम् अकारं वर्जयित्वा स्वरात् परस्य विसर्गस्य रेपे परे लोपे कृते पूर्वस्वरः दीर्घः च भवति अव्ययसम्बन्धिनः विसर्गस्य अकारात् परस्यापि लोपः भवति दिस् इस् व्हाट आई हैव गिवन इन माय बुक इन माय टेबल अंडरस्टैंड I have given. Please compare with this what the table what I have written. अस्तु जी You see the first point A, or you read this. Okay, you can read this. Rogo purvam akaram varjayitva kopi swaravarnah asti chet rogo pare repah asti chet rogo lopah bhavati visargasya lopah bhavati rogo purvam yah anvarnah asti tasya dirghadesha bhavati kila. इदानीं पश्यतु अकारं वर्जयित्वा स्वरात् परस्य विसर्गस्य रेपे परे लोपः भवति सेम थिंग राइट सेम थिंग ओनली what I wrote is given a simple language this is also good in fact of what I wrote in very simple language is written understand here akaram varjayitva excepting akara swara the visarga preceded by any swara other than akara followed by repa that visarga will what will happen lopah bhavati visarga means what visarga means repa only tasya lopah bhavati lopam after lope krite kim bhavati purva swarah tasya dirghadesha bhavati this is point number A what I wrote here in my table A then B you see अव्यय रेपात् पूर्वं कोपि किमपि
कोऽपि स्वरवर्णः अस्ति चेत् तस्य परे रेप अस्ति चेत् रेपस्य किं भवति लोपः भवति तस्य पूर्वं यः अन्वर्णः तस्य दीर्घादेशः भवति अत्र पश्यतु अव्ययसम्बन्धिनः विसर्गस्य अकारात् परस्यापि लोपः भवति even when preceded by short vowel what will happen tasya lopah bhavati understand the same thing can you follow what I'm saying yes Yes, Ji. now you see the example kavihi plus rachayati atra kavihi Visargah. kavihi ityukte tatra ru eva kila ru ityukte repah ityukte visargah tasya किं भवति विसर्ग रेपः अस्ति रेपात् रेपः अस्ति तस्य लोपः भूत्वा पूर्व किमस्ति इकारः अस्ति तस्य इकारः अस्ति दीर्घादेशः दीर्घादेशः भवति कवि रचयति एतावदेव भानुः प्लस् राजते अत्र भानु राजते कथं भानुः विसर्गः अस्ति किल पूर्वं किम् आसीत् सकारः अनन्तरं रू रू इत्युक्ते रेप तस्य रेपस्य किं भवति रेपात् परे लोपः भवति अनन्तरं पूर्व अन्वर्णस्य दीर्घादेशः भवति भानु राजते किल आम् जी now why visarga is saying sutram says what rory means what repa rory is repa only but why he says visarga you have to understand visarga means nothing but repa only becomes visarga right आम् जी so please clearly understand the repa at the end of padam only will become visarga that is why visarga we say when you join you have to go one step back what was there in the place of visarga repa so kavir plus rachayati that is how you have to join understand आम् जी even though kavihi rachayati is given you have to understand it is kavir plus rachayati that repa is because of ru and that is preceded by the any vowel other than akara if it is akara then it will get ukara adesha because here the visarga the repa is because of sakara ru that is different if it is avyaya repa let any vowel precede doesn't matter lopa bhavati example you see punaha plus ramate punaha atrapi visarga asti visargat purvam kim asti repah eva asti punar is the rep is the avyayam please note that we always say punaha but actually the form is punar only पुनर् प्रातर् अंतर् बहिर् इति रेपः अस्ति रेपस्य स्थाने विसर्गादेशः भवति तदा भवति पदान्ते भवति अतः पुनर् प्लस् रमते अत्र रेपात् रेपः अस्ति प्रथमरेपस्य किं भवति लोपः भवति पूर्वं किम् अस्ति अकारः अस्ति यद्यपि अकारः अस्ति रेपस्य किं भवति लोपः भवति किमर्थम् उकारादेशः न भवति वदतु किमर्थम् उकारादेशः न भवति तत्र अकारं विना अन्यस्वरः अस्ति इति कारणेन किमर्थम् उकारादेशः न भवति रेपस्य स्थाने रेपः तु अव्ययरेपः न रुरेपः अंडर्स्टाण्ड् आम् जी that is the answer if it is repa born of ru then it will get ukaradesha here it is not born of ru it is repa is naturally there in the avyaya that is why he says avyaya sambandhinaha visargasya akarat parasyapi lopah bhavati right this is what we know also it's not something new we are learning everything we know punaha plus ramate what will happen punah ramate repasya lopam krutva anantaram purva anvarnasya dirghadesha bhavati punah ramate iti is it okay now you get more examples आम् जी understand आम् जी yes if you say spashtam then I will ask question yes जी you can now Kausalya ji you also answer Rori sutrasya कोऽर्थः कः अर्थः रहरि कः अर्थः वदतु रः स्थाने रि परे रेपः लोपः भवति अनन्तरं दीर्घः अन् वर्गः पूर्वं दीर्घः भवति पूर्वस्थितस्य अन्वर्णस्य दीर्घादेशः भवति किल दीर्घः भवति आम् जी तत्तु कुत्र अस्ति नास्ति एव अत्र कुत्र अस्ति कुत्र पठितं
अत्र अस्ति वा? अनुवृत्तिरूपेण आगच्छति वा जी? Really? Okay, please tell me where it comes as जी नास्ति जी, that is अनुमानम. What is anumanam? Purvan will become dirgha is anumanam. You are giving purva anvarnasya sthane dirgha adesha bhavati. How can that be an anumanam? You are saying a rule. It's a vidhi. If it is vidhi, there must be a sutram. I am asking, where is that? How can it be anumanam? You cannot have anumanam for a vidhi. You cannot have. Vidhi is blue. Here, when you go, the green light is there. Green light means go. It is not anumanam. That is vidhi. Only green light is there. Then only vehicles can go. You can cross. Not anumanam. It's a rule. When red light is there, you have to stop. Vidhi. Is it anumanam or vidhi? Vidhi. Purvasya anvarnasya sthane dirghadesha bhavati. Vidhi va anumanam va? Vidhi chet sutram bhavati bhavitavim kila? कुत्र अस्ति तदेव मम प्रश्नः अत्र नास्ति कृपया पश्यतु रह रि केवलम् एतदेव सूत्रं यदि रेपस्य लोपः भवति चेत् रेपात् परे अनन्तरं किं भवति कृपया षष्ठम अध्याये तृतीयपादौ एकं सूत्रम् अस्ति तत् अत्र त्रिपादसूत्रस्य अप्लिकेशन् कृत्वा अनन्तरं सप्ताध्यायां वर्तमानस्य सूत्रं किं करणीयम् अप्लै करणीयं तत् सूत्रं दर्शयामः एकनिमिषम् अस्तु जी अत्र 6311 63 अस्ति वा 64 अत्र अस्ति पश्यतु 6311 कृपया पठतु दृलोपे पूर्वस्य दीर्घः अनः किमस्ति पूर्वस्य दीर्घः अणः अणः इत्युक्ते किम् अन् शब्दः अन्वर्णः अ इ उ तस्य स्थाने दीर्घादेशः भवति अनः स्थाने अनः दीर्घादेशः भवति अनः कुत्र भवितव्यं पूर्वस्य कस्मात् पूर्वं ढ्रालोपे इत्युक्ते किं डकारः रेप डकार प्लस रेप ढ्र तस्य लोपे यदि डकारः अस्ति चेत् अथवा रेपः अस्ति चेत् तस्य लोपे कृते पूर्वस्य स्थितस्य अनः दीर्घादेशः भवति इति सूत्रस्य अर्थः अस्तु जी यदि रेपात् परे रेपः अस्ति चेत् रेपस्य लोपं कृत्वा अनन्तरं पूर्वस्य स्थितस्य अनः दीर्घादेशः भवति अत्र किमर्थं ढ अस्ति ढ अपि अस्ति यदि डकारात् डकारे परे पश्यतु डकारात् डकारे परे अपि प्रथमडकारस्य लोपः भवति अनन्तरं पूर्वस्थितस्य अनः दीर्घादेशः भवति अतः एव ढ इति अत्र लिखितं पश्यतु रोरि अस्ति किल रोरि अनन्तरं किमस्ति इति 83 सूत्रसंज्ञा 14 जी 14 83 16 पश्यतु 13 पश्यतु किमस्ति 13 डो डे लोपः डो इत्युक्ते किं डः यथा रोरि तद्वदेव डः डे आम् जी डे इत्युक्ते डकारे परे सप्तमी विभक्ति षष्ठी विभक्ति डकारात् डकारे परे डकारस्य लोपः रेपात् रेपे परे रेपस्य लोपः लोपं कृत्वा डकार रेपयोः लोपं कृत्वा अनन्तरं किं कर्तव्यं दीर्घ स्थितस्य वर्णस्य दीर्घादेशः अन्वर्णस्य पूर्व अतः अत्र सूत्रस्य समाप्तिः कदा भवति ढ्रालोपे इति सूत्रस्य अप्लिकेशन् कृत्वा एव सम्पूर्णं भवति ढ्रालोपे पूर्वस्य
दीर्घो नः इति दीर्घो नः इति सूत्रस्यापि प्रसक्तिः भवति। सूत्रसङ्ख्या का 8363 सारी क्षम्यतां कुत्र अस्ति 63111 631 त्रिपादौ अस्ति डोरि अनन्तरं सपादसप्ताध्यायीं गत्वा अस्य सूत्रस्यापि प्रसक्तिः application कर्तव्यम्। Understand? जी Is apply 63111. Why is 63111 to be applied? Tell me why it should be applied. किमर्थं त्रिपादौ त्रिपादसूत्रस्य प्रयोगं करणीयं? Because what is the sutram says? Dralope, right? जी What is the sutram says? Dralope. डकारस्य अथवा रेपस्य लोपः कदा भवति? कुत्र भवति? कुत्र भवति? रेपस्य स्थाने न कुत्र भवति इत्युक्ते त्रिपादौ एव भवति किल रोरि जी त्रिपादवेव whether it is dakara repa tasya lopah tu 8314 सूत्र द्वारा एव भवति तत्तु त्रिपादौ एव अस्ति किल lopa of repa dakara happens only in tripadi but in sapada saptadhyayi dra lope it is given therefore because lopa it is given in sapada saptadhyayi and lopa happens only in tripadi therefore the 63111 to be applied after the application of 8314 understand confusing huh yes ji I will explain again repeat one more time listen carefully lopa of repa and dakara happens in tripadi by tripadi sutra right जी yes and after the lopa of dakara and repa the purva and become dirgha that is given where सपाद सप्ताध्यायम् sapada saptadhyaya if this sutra sapada saptadhyaya to be applied then for that the lopa should be applied before right जी and lopa sutra is in tripadi therefore tripadi sutra apply first and then you apply this sutra that is the logic जी otherwise this sutra will become useless redundant you understand so because Panini Maharishi has written this sutra pralope purvasya dirghonaha and the lopa can happen only in tripadi therefore after the application of the tripadi sutram you have to apply sapada saptadhyayi sutram iti we have to understand जी otherwise the sutram what will happen it is not so that is a prakriya that is how the prakriya is you have to understand like this यद्यपि ड्रलोपे पूर्वस्य दीर्घो अनः सपाद सप्ताध्यायां वर्तते तस्य प्रयोजनं कदा भवति डकार रेप ड्रलोपे एव भवति अतः त्रिपादौ सूत्रस्य प्रयोगं कृत्वा एव प्रलोपे पूर्वस्य दीर्घो अनः इति सूत्रस्य प्रसक्तिः भवति प्रलोपे पूर्वस्य दीर्घो अनः that sutra has got ashraya on the tripadi sutram there is a dependency of the application of pralope purvasya dīrgho anah on the tripadi sutra therefore after the application of tripadi sutram you have to apply pralope purvasya dīrgho anah iti sapada saptadhyayi sutram so this seems to be a violation of what we said before purvatra asiddham no it is not a violation this is how the prakriya is exception you can like that you can take okay now you understand this very good then after that next is Vyanjana Sandhi. Really now only Vyanjana Sandhi starts. Simple Sandhi, Vyanjana Sandhi. Maybe few Sandhis. I will try to complete this quickly.
I think you know Shruta Sandhi, all those things. Yes, ji. Only exercise, ji. But we don't know the Exercise. rules. But now you understand the prakrya after I teach this. Yes, ji. Okay, good. So Sandhi, Vyanjana Sandhi is there. We need at least 3-4, maybe 3 classes maximum. We need at least 1.5 hours. One class, but not time, not there. Okay, I think we can stop here. Any doubts, please ask. Doubts nasti ji. Whatever I teach you, please go and just have a look. You don't have to spend too much time, but Astu ji. just a look, one glance. Nischayana ji. So that if you have any doubt, you can ask. Okay, so we'll stop here. Ji. What happened to Shambhavi ji? She left halfway. Ji, I think she's not well, ji. Oh, okay. She said she's having some headache. The college itself, she told. College only you 4 people are there, right? Ji. Yes. Okay. So we'll stop here. And have you completed up to Kovida? Kovida, right? Yes, that's correct. Yes, ji. Kovida. You're done? Myself and Sambhavi done till Kovida. Till Kovida. Okay. Yes. Kovidaha. Vidaha. Okay. Kovida. So it must be then you must be knowing a reasonable Sanskritam, right? Yes. Ji, perhaps, ji. Sorry? Perhaps. What about you, Shambhavi? Sorry, Kausalya. Kausalya. Yes. Tell me, what about you? Next May only I'm going to write Kovida ji. Oh, okay. You learned on your own or somebody taught you? Pravesha. Ji, Samskrita Bharati classes we are attending, ji. And they come and teach you or do you go there? We have to go, ji. Contact classes only it's there. It is also in the Avinashilingam University only, ji. Oh, direct class. Ji, Samskrita Bharati Karyakartas will come there and take class for us. Okay. Do they teach the grammar part? No. Sutram grammar? Ji, till this last exam we had only online classes due to COVID. So first time I'm attending contact classes, so I don't know how they will teach me. Okay. So, okay. We can stop here. Astu ji. Om Purnamadah Purnamidham Purnat Purnamadachyate Purnasya Purnamadaya Purnamevavashishyate. Om Shanti Shanti Shanti. Harihi Om Shri Gurubhyo Namaha. Harihi Om. Dhanyavadaha. Dhanyawadaha ji. And Dhanyavadaha, ji. you please download that Ashtadhyayi Pravesha, that class, what I, Yeah, ji. We are doing, ji. and follow that. We cover not exhaustively, but I have done certain sutras very exhaustively. But that will not cover, but that will give you very good knowledge about this Vyakarana. Okay, so I speak weekly one class only. Astu, ji. Dhanyavadaha. Dhanyawad. Dhanyawadaha ji.